अस्तु वयम् अद्य प्रातःकालीन कक्षायां भवतां सर्वेषां स्वागतम्। धन्यवादः। भवतां स्वागतम्। सुप्रभातम्। मौनम्। एकं गीतं गायामः, पश्चात् कक्षां प्रारम्भं कुर्मः। अस्तु? सादरं समीहताम् उच्चै सादरं समीहताम् वन्दना विधीयताम् सादरं समीहताम् वन्दना विधीयताम् उच्चै सादरं समीहताम् वन्दना विधीयताम् श्रद्धया स्वमातृभू श्रद्धया स्वमातृभू समर्चना विधीयताम् समर्चना विधीयताम् पृथक लयेन सादरं समीहताम् वन्दना विधीयताम् सादरं समीहताम् वन्दना विधीयताम् श्रद्धया स्वमातृभू श्रद्धया स्वमातृभू समर्चना विधीयताम् समर्चना विधीयताम् सादरं समीहताम् वन्दना विधीयताम् वन्दना विधीयताम् चटका चटका रे चटका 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 रे चटका चिव चिव कूजसि त्वं विहगा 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 चटका चटका रे चटका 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 रे चटका चिव चिव कूजसि त्वं विहगा चिव चिव कूजसि त्वं विहगा नीडे निवससि सुखे नडयसे खादसि फलानि मधुराणि खादसि फलानि मधुराणि चटका चटका रे चटका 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 रे चटका चिव चिव कूजसि त्वं विहगा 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 मया कार्यं दत्तम् आसीत् शीघ्रं निष्कासयन्तु। एवमस्ति दत्तवान् दत्तवान् दत्तवन्तः दत्तवन्तः नतवान् नतवान् नतवन्तः नतवन्तः पीतवान् पीतवान् नीतवान् नीतवान् कृतवान् कृतवान् उत्थितवान् उदितवान् श्रुतवान् श्रुतवान् उक्तवान् उक्तवान् गीतवान् गीतवान् पठितवान् पठितवान् नीतवान् नीतवान् उच्चैः नीतवान् नीतवान् सम्प्रति
स्त्रीलिंग शब्द यथा दत्तवती दत्तवती दत्तवत्यः दत्तवत्यः दत्तवती दत्तवती दत्तवत्यः दत्तवत्यः दत्तवती दत्तवती कीर्ति कीर्ति ज्योमेट्री बॉक्स ज्योमेट्री बॉक्स दत्तवती दत्तवती स्वीकृतवती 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 हाँ? दत्तवती दत्तवती दत्तवत्यः दत्तवत्यः दत्तवती दत्तवती दत्तवत्यः दत्तवती नतवती नतवती नतवत्यः नतवत्यः पीतवती पीतवती पीतवत्यः पीतवत्यः नीतवती नीतवत्यः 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 दृष्टवती दृष्टवती दृष्टवत्यः दृष्टवत्यः अस्तु तर्हि भवतां सर्वेषां सञ्चिका एवं स्यात् कुत्र अस्ति होम्वर्क् गृहकार्यं दर्शयन्तु शीघ्रम् एवं कृत्वा सञ्चिकाः चिन्ता मास्तु येषां पार्श्वे अस्ति शीघ्रं उत्तमम् एवं कुर्वन्तु सर्वे कृतवती कृतवत्यः उत्तमम् दृष्टवती दृष्टवत्यः उत्तमम् अभवत् मौनम् अत्र केवलं संस्कृतं वक्तव्यम् आजे अत्र आदित्यः तिष्ठतु आदित्यः गच्छति गच्छति गच्छतु आदित्यः इतः गच्छति आदित्यः इतः गच्छति आदित्यः कुतः गच्छति आदित्यः कुतः गच्छति इतः गच्छति इतः गच्छति आगच्छतु आदित्यः आगच्छति आदित्यः आदित्यः ततः आगच्छति आदित्यः कुतः आगच्छति ततः आगच्छति इतः गच्छति ततः आगच्छति हाँ जी सम्यक् उपविशन्तु मौनं भूत्वा इतः गच्छति ततः आगच्छति इतः गच्छति आदित्यः इतः गच्छति ततः आगच्छति सिंहः इतः गच्छति ततः आगच्छति दिव्यांशु इतः गच्छति ततः आगच्छति पंकजा इतः गच्छति ततः आगच्छति सीता इतः गच्छति ततः आगच्छति इतः गच्छति ततः आगच्छति इतः ततः वदन्तु इतः ततः इतः ततः इतः ततः कुतः कुतः मतलब कहाँ से कुतः मतलब कहाँ से न इतः मतलब यहाँ से ततः मतलब वहाँ से कुतः मतलब कहाँ से समझ में आगतम अरे अद्य वयं हाँ दृश्यते दृश्यते आम न दृश्यते आम दृश्यते अस्तु फलं किम फलं किम वृक्षः पुस्तकं स्यूतः जलं मेघः दन्तः मुखं बालकः भवनं
वदन्तु एकवारं फलं पुस्तकं जलं पुस्तकं दन्तः बालकः वृक्षः स्यूतः मेघः मुखं भवनं वृक्षः वृक्षात् वृक्षः वृक्षात् स्यूतः स्यूतात् मेघः मेघात् मुखं मुखात् मुखं भवनं भवनात् गायकः नायकः धावकः पाठकः शिक्षकः आदित्यः आदित्यात् रजनीशः रजनीशात् अनीशः अनीशात् अस्तु अनीशः अनीशात् वृक्षः वृक्षात् गायकः गायकात् तर्हि फलं वृक्षात् पतति फलं वृक्षात् पतति फलं कुतः पतति उत्तमम् एक बार उच्चै फलं कुतः पतति फलं वृक्षात् पतति उच्चै एक साथ वदन्तु फलं कुतः पतति उत्तमम् पुस्तकं स्यूतात् पतति पुस्तकं कुतः पतति जलं मेघात् पतति उत्तमम् दन्तः मुखात् पतति बालकः भवनात् पतति बालकः पुनः एक बार नीचे तः शीघ्रं शीघ्रं बालकः हाँ जी दन्तः जलं पुस्तकं स्यूतात् पतति उत्तमम् फलं हाँ फल जो है वृक्ष से गिर रहा है तो वृक्षात् अस्तु समझ में आगतम वृक्षात् मुख से मुखात् मेघ मेघ से मेघात् मुखम मुखात् भवनम गायकः धावकः पाठकः वाचकः शिक्षकः छात्रः बालकः नायकः उट्टङ्ककः उष्ट्रः सिंह अजः अजात् अजः सिंह सिंहात् शेर सिंह शेर अस्तु श्रृगालः श्रृगालात् बिडालः बिडाला मतलब बिलाई बिडालः हाँ बिडालः बिडालात् अस्तु समझ में आगतम् तर्हि यस्य अन्तिमे अ भविष्यति अह वृक्षः गायकः नायकः पाठकः मेघः और मुखम् अम् अपि भविष्यति तर्हि आत् किम् आत् सूत्रमस्ति आत् सञ्चिकायां लिखन्तु लिखन्तु शीघ्रं मौनं भूत्वा लेखनीयं यथा वृक्षः तर्हि आत् वृक्षात् वृक्षः वृक्षात् आत् केवलं योजनीयम् आत् किं योजनीयम् आत् मौनं शीघ्रं लिखन्तु लेखने स्वीकरोतु शीघ्रम् अभवत् वृक्षः वृक्षात् अस्तु न दृश्यते
न दृश्यते दृश्यते आम दृश्यते न दृश्यते तर्हि न आत् अस्ति तालन्तम् मुखम मुखम आत् मुखात् मुखम मुखात् मौनम सीता याः याः यस्य अन्ते आ भविष्यति स्त्रीलिंगम तर्हि याः सीता सीतायाः हाँ जलेश्वर दृश्यते तो हाँ जी द्रोणी द्रोण्याः याः एवं लिखन्तु इदं सूत्रम् अस्ति पुल्लिंग के लिए आत् नपुंसकलिंगस्य कृते आत् और स्त्रीलिंग आ इत्यस्य कृते याः और ई अस्ति तर्हि याः इदं सूत्रम् दीज आर रूल्स ठीक है क्या है रूल्स है फ्रॉम देयर हाँ जी अत्र पश्यामः वदन्तु वस्त्रं वस्त्रं पेटिका पेटिका पुष्पं पुष्पं वाटिका वाटिका वदन्तु वाटिका विद्वान् काशी विद्वान् काशी विद्वान् काशी पर्यटकः मनाली पर्यटकः मनाली जलं द्रोणी पुष्पं वाटिका वस्त्रं पेटिका सम्प्रति वस्त्रं पेटिकायाः स्वीकरोति वस्त्रं पेटिकायाः हाँ पेटिका पेटिकायाः पेटिका पेटिकायाः सीता सीतायाः गीता गीतायाः ममता ममतायाः ललिता ललितायाः गुड़िया गुडियायाः रीमा रीमायाः सीमा सीमायाः गीता गीतायाः गीतायाः अस्तु समझ में आगतम् गीता गीतायाः पेटिका पेटिकायाः वाटिका वाटिकायाः अस्तु तर्हि वस्त्रं पेटिकायाः स्वीकरोति
वदन्तु वस्त्रं पेटिकायाः स्वीकरोति पूर्णं वाक्यं कंप्लीट सेंटेंस यू शुड बी स्पीक आल्सो कंप्लीट सेंटेंस ओके समझ में आगतम अंडरस्टैंड यस वस्त्रं कुतः स्वीकरोति वस्त्रं उत्तमं भवन्तः उत्तमा छात्राः सन्ति अत्र पश्यन्तु पुष्पं पुष्पं वाटिकायाः स्वीकरोति वाटिका से मतलब पुष्प जो है फूल जो है वाटिका मतलब फुलवारी से हाँ पुष्पं वाटिकायाः स्वीकरोति दृश्यते पुष्पं वाटिकायाः स्वीकरोति स्वीकरोति वस्त्रं पेटिकायाः स्वीकरोति गच्छतु शीघ्रं भवान् अपि गच्छति शीघ्रं गच्छतु दानं कृत्वा गच्छतु मौनं भूत्वा शीघ्रं शीघ्रं हाँ जी अत्र पश्यामः पुनः जलं द्रोणी द्रोण्याः द्रोणी द्रोण्याः स्वीकरोति पर्यटकः मनाल्याः मनाली स्वीकरोति न आगच्छति अत्र अस्ति आगच्छति पर्यटकः मनाल्याः आगच्छति विद्वान् काश्याः आगच्छति विद्वान् कुतः आगच्छति काश्याः आगच्छति पर्यटकः कुतः आगच्छति मनाल्याः आगच्छति मनाल्याः अस्तु कर्तरी कर्तर्याः द्रोणी द्रोण्याः अंकनी लेखनी लेखन्याः लेखनी कर्तरी कर्तर्याः अस्तु समझ में आगतम् यदा आ भविष्यति तर्हि याः भविष्यति और ई भविष्यति तदापि याः भविष्यति पेटिका पेटिकायाः और वाटिका गीता गायिका शिक्षिका अध्यापिका नायिका भाविका लेखिका गायिका नायिका नर्तकी नर्तक्याः नर्तकी द्रोणी द्रोण्याः अस्तु तर्हि इकारान्तं याः ठीक है अस्तु समझ में आगतं भवन्तः एकम् एकं वाक्यं वदन्ति वा दृष्ट्वा यथा अत्र पश्यतु अयं बालकः अत्र पश्यतु वस्त्रं पेटिकायाः स्वीकरोति वस्त्रं कुतः स्वीकरोति अहम यम पृच्छामि सा भवति अस्तु समझ में आगतं वस्त्रं कुतः स्वीकरोति वस्त्रं पेटिका स्वीकरोति पेटिकायाः स्वीकरोति उत्तमं शाबाश हाँ जी पुष्पं वाटिका स्वीकरोति पुष्पं वाटिकायाः स्वीकरोति वाटिकायाः स्वीकरोति अस्तु जलं द्रोण्याः स्वीकरोति जलं कुतः स्वीकरोति द्रोण्याः स्वीकरोति कुतः स्वीकरोति द्रोण्याः स्वीकरोति अस्तु उत्पीठिका सुधाकरः सुधाकरः उत्पीठिकायाः स्वीकरोति उत्पीठिकायाः स्वीकरोति मार्जनी उत्पीठिकायाः स्वीकरोति उत्पीठिकायाः स्वीकरोति अंकनी उत्पीठिकायाः स्वीकरोति संचिका पर्यङ्कात् स्वीकरोति
पर्यङ्कः पर्यङ्कात् गायकः गायकात् नायकः धावकः धावकात् शिक्षकः शिक्षकात् छात्रः शिक्षकः बाधकः बाधकात् अस्तु अग्रे सरामः मौनं भवामः क्यों बजा रहा घर है क्या अग्र अग्र पश्यामः संपत्ति हाँ जी ददाति ददाति दास्यति दास्यति ददातु संचिकां ददातु संचिकां ददातु संचिकां ददाति संचिकां ददाति संचिका दास्यति ददाति दास्यति ददाति दास्यति नमति नंस्यति नमति नंस्यति पिबति पास्यति पिबति पास्यति नयति नेष्यति पश्यति द्रक्ष्यति पश्यति द्रक्ष्यति हाँ गच्छतु शीघ्रं शीघ्रम् आगच्छतु हाँ करोमि करिष्यति करोमि उत्तिष्ठामि उत्तिष्ठति हाँ मौनं शृणोमि श्रोष्यामि वदामि वदिष्यामि गायामि गायिष्यामि गायामि गायिष्यामि वदामि वदिष्यामि शृणोमि श्रविष्यामि उत्तिष्ठामि उत्तिष्ठानं करिष्यामि करोमि करिष्यामि अस्तु समझातम् तर्हि ददाति हाँ वदन्तु मिलित्वा अत्र वदामः ददाति दास्यति नमति नंस्यति पिबति नयति पश्यति द्रक्ष्यति करोमि करिष्यति करोमि अस्तु अत्र स्यात् करोति करिष्यति उत्तिष्ठति हाँ जी उत्थानं करिष्यति शृणोमि श्रवणं करिष्यति वदामि वदिष्यति गायामि गायिष्यति हाँ तर्हि वर्तमान कालम भविष्यत् कालम ठीक है ददाति दास्यति ठीक है आगच्छतु हाँ जी एकः बालकः अस्ति गणेशः तस्य नाम किमस्ति गणेशः गणेशस्य प्रवासः कस्य प्रवासः
गणेशस्य प्रवासः कस्य प्रवासः गणेशस्य प्रवासः तर्हि 10 10तः 11 पर्यन्तं 10तः 11 पर्यन्तं तः पर्यन्तं परन्तु तः पर्यन्तं 12तः 13 पर्यन्तं 14तः 16 पर्यन्तं 17तः 18 पर्यन्तं 19तः 21 पर्यन्तं 22तः 23 पर्यन्तं 24तः 25 पर्यन्तं 26तः 27 पर्यन्तं 28तः 29 पर्यन्तं 30तः 31 पर्यन्तं तः पर्यन्तं तः पर्यन्तं गणेशः 10तः 11 पर्यन्तं शिमलां गच्छति गणेशः 12तः 13 पर्यन्तं अमृतसरं गच्छति परन्तु गणेशः 14तः 16 पर्यन्तं देहलीं गच्छति हाँ जी 17तः 18 पर्यन्तं मथुरां गच्छति 19तः 21 पर्यन्तं आगरां गच्छति 22तः 23 पर्यन्तं त्र्यम्बकेश्वरं गच्छति त्र्यम्बकेश्वरं गच्छति 24तः 25 पर्यन्तं बेंगलुरुं गच्छति 26तः 27 पर्यन्तं तिरुवनन्तपुरं गच्छति 28तः 29 पर्यन्तं कन्याकुमारी गच्छति 30तः 31 पर्यन्तं रामेश्वरं गच्छति तः पर्यन्तं तः पर्यन्तं अब अस्माकं अवकाशः अस्ति 1 जून से 22 जून पर्यन्तं ग्रीष्म अवकाशः तर्हि तः पर्यन्तम् अत्र लिखामः चिन्ता नास्ति हाँ जी हाँ समझ में आगमिष्यति अत्र परन्तु तः पर्यन्तं तः पर्यन्तम् अस्तु से पर्यंत मतलब यहाँ से उतना तक जैसे 1 तः 5 पर्यंत मतलब 1 से 5 तक 1 तः 22 पर्यन्तम हाँ तो 22 मतलब 22 अस्तु समझ में आगतम् एवं लिखन्तु तः पर्यन्तम् शीघ्रं लिखामः
उत्तिष्ठ। अत्र तिष्ठतु। उत्तमम्। लिखितवन्तः सर्वे? हाँ जी, वदामः। किं कुत्र कति कदा, किं कुत्र कति कदा, किं कुत्र कति कदा, किं कुत्र कति कदा, कुतः कथं किमर्थं, कुतः कुतः कथं किमर्थं, किं कुत्र कति कदा, किं कुत्र कति कदा, कुतः कथं किमर्थं, कुतः कथं किमर्थं, किं कुत्र कति कदा, किं कुत्र कति कदा, कुतः कथं किमर्थं, कुतः कथं किमर्थम्, अद्य कः वासरः, अद्य रविवासरः, अद्य कः वासरः, श्वः कः वासरः, परश्वः कः वासरः, परश्वः कः वासरः, अद्य कः वासरः, ह्यः कः वासरः, प्रह्यः कः वासरः, प्रपरह्यः कः वासरः। उत्तमम्। एकवादनम्, एकवादनम्, द्विवादनम्, त्रिवादनम्, अस्तु। सपाद एकवादनम्, सपाद 10 वादनम्, सपाद एकादश वादनम्, सपाद। अस्तु, उत्तमम्। सार्ध, सार्ध एकवादनम्, सार्ध एकादश वादनम्, सार्ध। पादोन एकवादनम्, पादोन द्विवादनम्, पादोन त्रिवादनम्, पादोन चतुर्वादनम्, पादोन पंचवादनम्, पादोन षड्वादनम्, पादोन अष्टवादनम्, पादोन नववादनम्, पादोन दशवादनम्, पादोन एकादशवादनम्, पादोन द्वादशवादनम्। अस्तु, घटी समय अभवत् सब और वासरः अपि अभवत्। हाँ, हाँ, सम्प्रति संख्या क्रीडां कुर्मः। क्रीडा समय को उपविशतु। पहले एते, उसके पश्चात एते। जैसे पहले ये लोग, पश्चात एते। हाँ, एकम, वदतु एकम, द्वे, त्रीणि, चत्वारि, पञ्च, षट्, सप्त, अष्ट, हाँ, नव, नव, दश। बस 10 जना पहले खेलामः। पहले 10 जना, उसके पश्चात एते। एते केवलं पश्यन्ति, पुनः एते। हाँ, भविष्यति भविष्यति। हाँ, जैसे किमस्ति, क्रीडा का नाम अस्ति संख्या क्रीडा। किमस्ति नाम? संख्या क्रीडा। किं कुर्मः? एकम, तो एकम वक्तव्यम, द्वे न वक्तव्यम। जिसके पास सम संख्या आगमिष्यति सः न वदति।
हाँ नहीं बोलेंगे। आज इसके बाद विषम संख्या आगच्छति सा सा वदति। हाँ जैसे हाँ बोलेंगे, समझ में आगतम। और पुनः उल्टा भविष्यति, और या विस्मृतवान सा आउट। हाँ जैसे वदतु एकम, हाँ द्वे न वक्तव्यम। हाँ द्वे सम संख्या अस्ति, और चत्वारि और षड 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 हाँ, और अष्ट हाँ पवन अस्तु। हाँ कबड्डी क्रीडामः सायंकाले कबड्डी क्रीडामः। हाँ हाँ उत्तमम्। अहं गतवान् आसम्। अस्तु चिन्ता नास्ति। हाँ पश्यामः। एकं द्वे त्रीणि चत्वारि पञ्च षड् सप्त अष्ट नव 10 10 जना। तो हाँ भवन्तः पश्यन्तु, जैसे एकम और द्वे नहीं बोलना है, त्रीणि बोलना है, वदतु त्रीणि हाँ नहीं बोलना है, हाँ हाँ नहीं बोलना है। तो अब जल्दी जल्दी एवं कुर्मा, एक पे एक बोलना है और दो वाले को नमस्ते जी बोलना है। कि मदामा नमस्ते जी, कि मदामा चार वाले को जो सम संख्या से सा नमस्ते जी बोल, सम संख्या समझ में आगतम। फिर रिपीट भविष्यति। हाँ जी एकम हाँ उत्तमम त्रीणि हाँ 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 जी नमस्ते जी। पुनः एक बार हम आगे, आप उधर से एकम ना द्वे न द्वे नमस्ते जी। हाँ ना ना त्रीणि हाँ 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 जी हाँ ना पंच पंच वक्तव्य। हाँ नमस्ते जी वक्तव्य। अस्तु अस्तु हाँ पुनः एक बार अस्तु इतः इतः पुनः एक बार हाँ पुनः एकम हाँ हाँ नमस्ते जी हाँ आनंदम नागच्छति। एवं कुर्मा, आप लोग नहीं बोलेंगे कि ये आउट ये आउट, ठीक है। हस्तम उपरि आकाशः भूमि पातालम, आकाशः भूमि पातालम। वक्तव्यम न केवलम करणीयम वक्तव्यम। आकाशः भूमि पातालम। एक बार चांस देते हैं, एक बार चांस नहीं देंगे। इसका मतलब है ऊपर आकाश, ठीक है, बीच में भूमि, नीचे पातालम। तो मैं उल्टा करिष्यामि वदामि अपि उल्टा। तो यद वदामि जो बोलूंगा तद करणीयम, यद करोमि तद न करणीयम, नहीं तो आउट। समझ में आगतम? समझ में आगतम? आकाश भूमि पातालम। हाँ मौनम नहीं बोलना है। के कौन कौन एवं कृतवान आसीत? नहीं, दूसरे किसी को नहीं बोलना है। हाँ उत्तम। हाँ आकाशा भूमि पातालम। भूमि आकाश भूमि
पातालम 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 आउट भूमि आकाशः आकाशः पातालम भूमि पातालम आकाशः आकाशः पातालम आकाशः पातालम भूमि भूमि केचन आउट सन्ति केचन आउट न सन्ति ठीक है तरी बुद्धि द्वारा क्रीडामः चेत् ध्यानम् एकत्र भविष्यति ठीक है एकं गीतं गायामः भैया छुट्टी परन्तु पठामि संस्कृतं नित्यं पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि ध्यायामि संस्कृतं सम्यक् ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् सादरं समीहताम् वन्दना विधीयताम् श्रद्धया स्वमातृभू समर्चना विधीयताम् आपदो भवन्तु वा विद्युतो लसन्तु वा आपदो भवन्तु वा विद्युतो लसन्तु वा आयुधानि भूरिशोऽपि मस्तके पतन्तु वा धीरता न हीयताम् वीरता विधीयताम् निर्भयेन चेतसा पदं पुरो निधीयताम् सादरं समीहताम् वन्दना विधीयताम् वन्दना विधीयताम् श्रद्धया स्वमातृभू समर्चना विधीयताम् समर्चना विधीयताम् समर्चना विधीयताम् भवन्तः एकं गीतं स्मरन्तु एक गीत स्मरणं कुर्वन्तु किं गीतं लिखितवान् अस्मि चटका चटका अथवा हाँ सुरस सुबोधा विश्वमनोजा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना सुरस सुबोधा विश्वमनोजा ललिता हृद्या रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना व्यास विरचिता
गणेश लिखिता गणेश लिखिता रामायण च पुण्यकथा रामायण च पुण्यकथा किं वदामः रामायण च पुण्यकथा रामायण च पुण्यकथा सुरस सुबोधा विश्वमनोज्या सुरसुबोधा विश्वमनोजा ललिता हृद्या रमणीया ललिता हृदया रमणीया अमृतवाणी संस्कृत भाषा अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना अस्तु नमो नमः वयं शीघ्रं गच्छामः स्नानं कृत्वा मन्दिरम् आगच्छामः समय सायंकाले आगच्छामः समयानुसारं पुनः पठिष्यामः सायंकाले और क्रीडा करिष्यामः खेलेंगे भी हाँ? सार्धपञ्चवादने अस्तु तर्हि पञ्चवादने आगच्छन्तु हाँ